नाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशमेकवदनं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं भवभयहरं सर्वदुःखैकनाथं भवसम्भवभीतिवेदनं सुखसम्पत्करुणानुकेतनं व्रतदानतपक्रियाफलं सहजानन्दगुरुं भजे सदा करुणामयचारुगोचरं शरणायातजनादिगोचरं पतितोद्धरणाय तत्परं सहजानन्दगुरुं भजे सदा निजतत्त्वकथावबोधनं जनताया स्वतएव दुर्गमम् इति चिन्त्यगुरुपरिग्रहं सहजानन्दगुरुं भजे सदा विधिशम्भुमुखेन भवपाप्यन्ति परिभ्रमातुरम् अपितार्यमनोनरप्रभं सहजानन्दगुरुं भजे सदा निजपादपयोजकीर्तनं सततं स्यात्भवदीवगोचरम् इति यः कुरुते क्रतुः